गात्रसंस्पर्शं रावणस्य बलाद्गता अनीशा किं करिष्यामि विनाथा विवशा सती यदि रामो दशग्रीवमिह हत्वा सबान्धवम् मामितो गृह्य गच्छेत तत्तस्य सदृशं भवेत् श्रुता हि दृष्टाश्च मया पराक्रमा महात्मनस्तस्य रणावमर्दिनः न देवगन्धर्वभुजङ्गराक्षसा भवन्ति रामेण समाहि संयुगे समीक्ष्य तन्संयति चित्रकार्मुकं महाबलं वासवतुल्यविक्रमं सलक्ष्मणं को विषहेत राघवं हुताशनन्दीप्तमिवानिलेरितं सलक्ष्मणं राघवमाजिमर्दनं दिशागजं मत्तमिव व्यवस्थितम् सहेतको वानरमुख्यसंयुगे युगान्तसूर्यप्रतिमं शरार्चिषम् समे हरिश्रेष्ठसलक्ष्मणं पतिं सयूथपङ्क्षिप्रमिहोपपादय चिराय रामं प्रतिशोककर्षितां कुरुष्व मां वानरमुख्यहर्षिताम् इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 37 सर्गः 38 सर्गः ततः स कपिशार्दूलस्तेन वाक्येन हर्षितः सीतामुवाच तच्छ्रुत्वा वाक्यं वाक्यविशारदः युक्तरूपं त्वया देवी भाषितं शुभदर्शने सदृशं स्त्रीस्वभावस्य साध्वीनां विनयस्य च स्त्रीत्वं न तु समर्थं हि सागरं व्यतिवर्तितुं मामधिष्ठाय विस्तीर्णं शतयोजनमायतम् द्वितीयं कारणं यच्च ब्रवीषि विनयान्विते रामादन्यस्य नार्हामि संस्पर्शमिति जानकी एतत्ते देवि सदृशं पत्न्यास्तस्य महात्मनः काह्यन्या त्वामृते देवी ब्रूयाद्वचनमीदृशम् श्रोष्यते चैव काकुत्स्थः सर्वं निरवशेषतः चेष्टितं यत्त्वया देवी भाषितं मम चाग्रतः कारणैर्बहुभिर्देवी रामप्रियचिकीर्षया स्नेहप्रस्कन्नमनसा मयैतत्समुदीरितम् लङ्काया दुष्प्रवेशत्वात् दुस्तरत्वान् महोदधेः सामर्थ्यादात्मनश्चैव मयैतत्समुदीरितम् इच्छामि त्वां समानेतुमद्यैव रघुबन्धुना गुरुस्नेहेन भक्त्या च नान्यथैतदुदाहृतम् यदि नोत्सहसे यातुं मया सार्थमनिन्दिते अभिज्ञानं प्रयच्छत्वं जानीयाद्राघवो हि यत् एवमुक्ता हनुमता सीता सुरसुतोपमा उवाच वचनं मन्दं बाष्पप्रग्रथिताक्षरम् इदं श्रेष्ठमभिज्ञानं ब्रूयास्त्वं तु मम प्रियम् शैलस्य चित्रकूटस्य पादे पूर्वोत्तरे पुरा तापसाश्रमवासिन्याः प्राज्यमूलफलोदके तस्मिन् सिद्धाश्रमे देशे
मन्दाकिन्या विदूरतः तस्योपवनषण्डेषु नानापुष्पसुगन्धिषु विहृत्य सलिलक्लिन्ना ममाङ्के समुपाविशः। ततो मांससमायुक्तो वायसः पर्यतुण्डयत् तमहं लोष्टमुद्यम्य वारयामि स्म वायसम्। दारयन् स च मां काकस्तत्रैव परिलीयते न चाप्युपारमन्मांसाद्भक्षार्थी बलिभोजनः। उत्कर्षन्त्याञ्च रशनां क्रुद्धायां मयि पक्षिणी स्रस्यमाने च वसने ततो दृष्टा त्वया ह्यहम्। त्वयापहसिता चाहं क्रुद्धा संलज्जिता तदा भक्षगृध्नेन काकेन दारिता त्वामुपागता। आसीनस्य च ते श्रान्ता पुनरुत्सङ्गमाविशम् क्रुध्यन्ते च प्रहृष्टेन त्वयाहं परिसान्त्विता। बाष्पपूर्णमुखी मन्दं चक्षुषी परिमार्जति लक्षिताहं त्वया नाथ वायसेन प्रकोपिता। परिश्रमात् प्रसुप्ता च राघवाङ्केऽप्यहं चिरं पर्यायेण प्रसुप्तश्च ममाङ्के भरताग्रजः। स तत्र पुनरेवाथ वायसः समुपागमत् ततः सुप्तप्रबुद्धां मां रामस्याङ्कात् समुत्थिताम् वायसः सहसागम्य विददारस्तनान्तरे पुनः पुनरथोत्पत्य विददार समां भृशम्। ततः समुक्षितो रामो मुक्तैः शोणितबिन्दुभिः वायसेन ततस्तेन बलवत्क्लिश्यमानया। समया बोधितः श्रीमान् सुखसुप्तः परन्तपः समान् दृष्ट्वा महाबाहुर्वितुन्नांस्तनयोस्तदा आशीविष इव क्रुद्धः श्वसन् वाक्यमभाषत। केन तेनागनासूरो विक्षतं वै स्तनान्तरम् कः क्रीडति सरोषेण पञ्चवक्त्रेण भोगिना। वीक्षमाणस्ततस्तं वै वायसन् समुदैक्षत नखैः सरुधिरैस्तीक्ष्णैर्मामेवाभिमुखं स्थितम्। पुत्रः किल सशक्रस्य वायसः पततां वरः धरान्तरगतः शीघ्रं पवनस्य गतौ समः। ततस्तस्मिन् महाबाहुः कोपसंवर्तिते क्षणः वायसे कृतवान् क्रूरां मतिं मतिमतां वरः। सदर्भं संस्तराद्गृह्य ब्राह्मेणास्त्रेण योजयत् सदीप्त इव कालाग्निर्जज्ज्वालाभिमुखो द्विजम्। सतं प्रदीप्तं चिक्षेप दर्भन्तं वायसं प्रति ततस्तं वायसन्दर्भः सोऽम्बरेणुजगामः। अनुसृष्टस्तदा काको जगाम विविधां गतिम् त्राणकाम इमं लोकं सर्वं वै विचचारः। स पित्रा च परित्यक्तः सुरैश्च समहर्षिभिः त्रीन् लोकान् सम्परिक्रम्य तमेव शरणं गतः। सतन्निपतितं भूमौ शरण्यः शरणागतं वधार्हमपि काकुत्स्थः
कृपया पर्यपालयत्। परिद्यूनं विषण्णं च सतमायान्तमब्रवीत्। मोघं कर्तुं न शक्यन्तो ब्राह्ममस्त्रं तदुच्यताम्। हिनस्तु दक्षिणाक्षित्वच्छर इत्यथसोऽब्रवीत्। ततस्तस्याक्षिकाकस्य हिनस्ति स्म स दक्षिणं। दत्त्वा स दक्षिणं नेत्रं प्राणेभ्यः परिरक्षितः। स रामाय नमस्कृत्य राज्ञे दशरथाय च विसृष्टस्तेन वीरेण प्रतिपेदे स्वमालयम्। मत्कृते काकमात्रे तु ब्रह्मास्त्रं समुदीरितं। कस्माद्यो मां हरेत्वत्तः क्षमसे तं महीपते। स कुरुष्व महोत्साहः कृपां मयि नरर्षभ। त्वया नाथवती नाथ ह्यनाथा इव दृश्यते। आनृशंस्यं परो धर्मस्त्वत्त एव मया श्रुतः। जानामि त्वां महावीर्यं महोत्साहं महाबलम्। अपारपारमक्षोभ्यं गाम्भीर्यात् सागरोपमम्। भर्तारं स समुद्राय धरण्या वासवोपमम्। एवमस्त्रविदां श्रेष्ठः सत्यवान् बलवानपि। किमर्थमस्त्रं रक्षस्सु न योजयसि राघव। न नागा नापि गन्धर्वा नासुरा न मरुद्गणाः। रामस्य समरे वेगं शक्ताः प्रतिसमाधितुम्। तस्य वीर्यवतः कश्चिद्यद्यस्ति मयि सम्भ्रमः। किमर्थं न शरैस्तीक्ष्णैः क्षयन् नयति राक्षसान्। भ्रातुरादेशमादाय लक्ष्मणो वा परन्तपः। कस्य हेतोर्न मां वीरः परित्राति महाबलः। यदि तौ पुरुषव्याघ्रौ वाय्वग्निसमतेजसौ सुराणामपि दुर्धर्षौ किमर्थं मामुपेक्षतः। ममैव दुष्कृतं किञ्चिन्महदस्ति न संशयः। समर्थावपि तौ यन्मां नावेक्षेते परन्तपौ। वैदेह्या वचनं श्रुत्वा करुणं साश्रुभाषितम्। अथाब्रवीन्महातेजा हनुमान् मारुतात्मजः। त्वच्छोकविमुखो रामो देवि सत्येन मे शपे। रामे दुःखाभिपन्ने च लक्ष्मणः परितप्यते। कथञ्चिद्भवति दृष्टा न कालः परिशोचितुम्। इमं मुहूर्तं दुःखानां द्रक्ष्यस्यन्तमनिन्दिते। तावुभौ पुरुषव्याघ्रौ राजपुत्रौ महाबलौ। त्वद्दर्शनकृतोत्साहौ लङ्कां भस्मीकरिष्यतः। हत्वा च समरे क्रूरं रावणं सह बान्धवं। राघवस्त्वां विशालाक्षी नेष्यति स्वां पुरीं प्रति। ब्रूहि यद्राघवो वाच्यो लक्ष्मणश्च महाबलः। सुग्रीवो वापि तेजस्वी हरयोऽपि समागताः। इत्युक्तवती तस्मिंस्तु सीता सुरसुतोपमा। उवाच शोकसन्तप्ता हनुमन्तं प्लवङ्गमम्। कौसल्यालोकभर्तारं सुषुवेयं मनस्विनी।
तं ममार्थे सुखं पृच्छ शिरसा चाभिवादय स्रजश्च सर्वरत्नानि प्रियायाश्च वराङ्गनाः ऐश्वर्यञ्च विशालायां पृथिव्यामपि दुर्लभम् पितरं मातरं चैव सम्मान्याभिप्रसाद्य च अनुप्रव्रजितो रामं सुमित्रायेन सुप्रजाः आनुकूल्येन धर्मात्मा त्यक्त्वा सुखमनुत्तमम् अनुगच्छति काकुत्स्थं भ्रातरं पालयन् वने सिंहस्कन्धो महाबाहुर्मनस्वी प्रियदर्शनः पितृवद्वर्तते रामे मातृवन्मान् समाचरन् ह्रियमाणान् तदा वीरो न तु मां वेद लक्ष्मणः वृद्धोपसेवी लक्ष्मीवान् शक्तो न बहुभाषिता राजपुत्रः प्रियश्रेष्ठः सदृशश्वशुरस्य मे मत्तः प्रियतरो नित्यं भ्राता रामस्य लक्ष्मणः नियुक्तो धुर्यस्यान्तो तामुद्वहति वीर्यवान् यं दृष्ट्वा राघवो नैव वृत्तमार्यमनुस्मरेत् सममार्थाय कुशलं वक्तव्यो वचनान् मम मृदुर्नित्यं शुचिर्दक्षः प्रियो रामस्य लक्ष्मणः यथा हि वानरश्रेष्ठ दुःखक्षयकरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम राघवस्त्वत्समारम्भान् मयि यत्नपरो भवेत् इदं ब्रूयाश्च मे नाथं शूरं रामं पुनः पुनः जीवितं धारयिष्यामि मासं दशरथात्मज ऊर्ध्वं मासान्न जीवेयं सत्येनाहं ब्रवीमि ते रावणेनोपरुद्धां मां निकृत्या पापकर्मणा त्रातुमर्हसि वीरत्वं पातालादिव कौशिकीं ततो वस्त्रगतं मुक्त्वा दिव्यं चूडामणिं शुभं प्रदेयो राघवायेति सीता हनुमते ददौ प्रतिगृह्य ततो वीरो मणिरत्नमनुत्तमम् अङ्गुल्या योजयामास न ह्यस्य प्राभवद्भुजः मणिरत्नं कपिवरः प्रतिगृह्याभिवाद्य च सीतां प्रदक्षिणं कृत्वा प्रणतः पार्श्वतस्थितः हर्षेण महता युक्तः सीतादर्शनजेन सह हृदयेन गतो रामं शरीरेण तु विष्ठितः मणिवरमुपगृह्य तं महार्हं जनकनृपात्मजया धृतं प्रभावात् गिरिरिव पवनावधूतमुक्तः सुखितमनाः प्रतिसङ्क्रमं प्रपेदे इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 38 सर्गः 39 सर्गः मणिं दत्त्वा ततः सीता हनुमन्तमथाब्रवीत् अभिज्ञानमभिज्ञातमेतद्रामाय तत्त्वतः मणिं तु दृष्ट्वा रामो वै त्रयाणां संस्मरिष्यति वीरो जनन्या मम च राज्ञो दशरथस्य च
स भूयस्त्वं समुत्साहे चोदितो हरिसत्तम अस्मिन् कार्यसमारम्भे प्रचिन्तय यदुत्तरम् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम हनुमन्यत्नमास्थाय दुःखक्षयकरो भव तस्य चिन्तयतो यत्नो दुःखक्षयकरो भवेत् स तथेति प्रतिज्ञाय मारुतिर्भीमविक्रमः शिरसा वन्द्य वैदेहीं गमनायोपचक्रमे ज्ञात्वा सम्प्रस्थितं देवी वानरं मारुतात्मजम् बाष्पगद्गदया वाचा मैथिली वाक्यमब्रवीत् कुशलं हनुमन् ब्रूयाः सहितौ रामलक्ष्मणौ सुग्रीवं च सहामात्यं वृद्धान् सर्वांश्च वानरान् ब्रूयास्त्वं वानरश्रेष्ठ कुशलं धर्मसंहितं यथा स च महाबाहुर्मां तारयति राघवः अस्माद्दुःखाम्बुसंरोधात् त्वं समाधातुमर्हसि जीवन्तीं मां यथा रामः सम्भावयति कीर्तिमान् तत्तथा हनुमन्वाच्यं वाचा धर्ममवाप्नुहि नित्यमुत्साहयुक्ताश्च वाचः श्रुत्वा त्वयेरिताः वर्धिष्यते दाशरथेः पौरुषं मदवाप्तये मत्सन्देशयुता वाचस्त्वत्तः श्रुत्वैव राघवः पराक्रमविधिं वीरो विधिवत् संविधास्यति सीताया वचनं श्रुत्वा हनुमान् मारुतात्मजः शिरस्यञ्जलिमाधाय वाक्यमुत्तरमब्रवीत् क्षिप्रमेष्यति काकुत्स्थो हरिवृक्षप्रवरैर्वृतः यस्ते युधि विजित्यारीन् शोकं व्यपनयिष्यति न हि पश्यामि मर्त्येषु नासुरेषु सुरेषु वा यस्तस्य क्षिपतो बाणान् स्थातुमुत्सहते ग्रतः अप्यर्कमपि पर्जन्यमपि वैवस्वतं यमं स हि सोढुं रणे शक्तस्तव हेतोर्विशेषतः स हि सागरपर्यन्तां महीं शासितुमीहति त्वन्निमित्तो हि रामस्य जयो जनकनन्दिनी तस्य तद्वचनं श्रुत्वा सम्यक् सत्यं सुभाषितं जानकी बहुमेनेथ वचनं चेदमब्रवीत् ततस्तं प्रस्थितं सीता वीक्षमाणा पुनः पुनः भर्तृस्नेहान्वितं वाक्यं सौहार्दादनुमानयत् यदि वा मन्यसे वीर वसैकाहमरिन्दम कस्मिंश्चित् संवृते देशे विश्रान्तश्वो गमिष्यसि मम चेदल्पभाग्यायाः सान्निध्यात्तव वानर अस्य शोकस्य महतो मुहूर्तं मोक्षणं भवेत् गते हि हरिशार्दूल पुनरागमनायतु प्राणानामपि सन्देहो मम स्यान्नात्र संशयः तवादर्शनजः शोको भूयो मां परितापयेत् दुःखाद्दुःखपरामृष्टां दीपयन्निव वानर
अयं च वीरसन्देहस्तिष्ठतीव ममाग्रतः सुमहांस्त्वत्सहायेषु हरिवृक्षेषु हरीश्वर कथन्नु खलु दुष्पारं तरिष्यन्ति महोदधिं तानि हरिवृक्षसैन्यानि तौ वा नरवरात्मजौ त्रयाणामेव भूतानां सागरस्यास्य लङ्घने शक्तिः स्याद्वै न ते यस्य तव वा मारुतस्य वा तदस्मिन् कार्यनिर्योगे वीरैवं दुरतिक्रमे किं पश्यसि समाधानं त्वं हि कार्यविदां वरः काममस्य त्वमेवैकः कार्यस्य परिसाधने पर्याप्तः परवीरघ्न यशस्यस्ते फलोदयः बलैः समग्रैर्यदि मां रावणं जित्य संयुगे विजयी स्वपुरीं यायात् तत्तस्य सदृशं भवेत् शरैस्तु संकुलां कृत्वा लङ्कां परबलार्दनः मान्नयेद्यदि काकुत्स्थः तत्तस्य सदृशं भवेत् तद्यथा तस्य विक्रान्तमनुरूपं महात्मनः भवेदाहवशूरस्य तथा त्वमुपपादय तदर्थोपहितं वाक्यं सहितं हेतुसंहितं निशम्य हनुमान् शेषं वाक्यमुत्तरमब्रवीत् देवि हरिवृक्षसैन्यानामीश्वरः प्लवतां वरः सुग्रीवः सत्त्वसम्पन्नस्तवार्थे कृतनिश्चयः स वानरसहस्राणां कोटिभिरभिसंवृतः क्षिप्रमेष्यति वैदेही राक्षसानान्निबर्हणः तस्य विक्रमसम्पन्नाः सत्त्ववन्तो महाबलाः मनस्सङ्कल्पसम्पाता निदेशे हरयस्थिताः येषान्नो परिनाथस्तान्न तिर्यक्सज्जते गतिः न च कर्मसु सीदन्ते महत्स्वमिततेजसः असकृत्तैर्महोत्साहैः ससागरधराधरा प्रदक्षिणीकृता भूमिर्वायुमार्गानुसारिभिः मद्विशिष्टाश्च तुल्याश्च सन्ति तत्र वनौकसः मत्तः प्रत्यवरः कश्चिन्नास्ति सुग्रीवसन्निधौ अहं तावदिह प्राप्तः किं पुनस्ते महाबलाः न हि प्रकृष्टाः प्रेष्यन्ते हीतरे जनाः तदलं परितापेन देवि शोको व्यपैतु ते एकोत्पातेन ते लङ्कामेष्यन्ति हरियूथपाः मम पृष्ठगतौ तौ च चन्द्रसूर्याविवोदितौ त्वत्सकाशं महासत्त्वौ नृसिंहावागमिष्यतः तौ हि वीरौ नरवरौ सहितौ रामलक्ष्मणौ आगम्य नगरीं लङ्कां सायकैर्विधमिष्यतः सगणं रावणं हत्वा राघवो रघुनन्दनः त्वामादाय वरारोहे स्वपुरं प्रति यास्यति तदाश्वसि हि भद्रन्ते भवत्वं कालकाङ्क्षिणी न चिराद्रक्ष्यसे रामं प्रज्वलन्तमिवानलं निहते राक्षसेन्द्रेऽस्मिन् सपुत्रामात्यबान्धवे
त्वं समेष्यसि रामेण शशाङ्केनेव रोहिणी क्षिप्रं त्वं देवि शोकस्य पारं यास्यसि मैथिली रावणं चैव रामेण निहतं द्रक्ष्यसे चिरात् एवमाश्वास्य वैदेहीं हनुमान् मारुतात्मजः गमनाय मतिं कृत्वा वैदेहीं पुनरब्रवीत् तमरिघ्नं कृतात्मानं क्षिप्रं द्रक्ष्यसि राघवं लक्ष्मणं च धनुष्पाणिं लङ्काद्वारमुपस्थितम् नखदंष्ट्रायुधान् वीरान् सिंहशार्दूलविक्रमान् वानरान् वारणेन्द्राभान् क्षिप्रं द्रक्ष्यसि सङ्गतान् शैलाम्बुदनिकाशानां लङ्कामलयसानुषु नर्दतां कपिमुख्यानामार्ये यूधान्यनेकशः स तु मर्मणि घोरेण ताडितो मन्मथेषुणा न शर्म लभते रामः सिंहार्दित इव द्विपः मारुतो देवि शोकेन मा भूत्ते मनसो प्रियम् शचीवपत्या शक्रेण भर्त्रा नाथवती ह्यसि रामाद्विशिष्टः कोऽन्योऽस्ति कश्चित् सौमित्रिणा समः अग्निमारुतकल्पौ तौ भ्रातरौ तव संश्रयौ नास्मिंश्चिरं वत्स्यसि देवि देशे रक्षो गणैरध्युषितेति रौद्रे न ते चिरादागमनं प्रियस्य क्षमस्व मत्सङ्गमकालमात्रम् इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 39 सर्गः 40 सर्गः श्रुत्वा तु वचनं तस्य वायुसूनोर्महात्मनः उवाचात्महितं वाक्यं सीतासुरसुतोपमा त्वां दृष्ट्वा प्रियवक्तारं सम्प्रहृष्यामि वानरः अर्धसञ्जातसस्येव वृष्टिं प्राप्य वसुन्धरा यथा तं पुरुषव्याघ्रं गात्रैः शोकाभिकर्षितैः संस्पृशेयं स कामाहं तथा कुरु दयां मयि अभिज्ञानं च रामस्य दद्या हरिगणोत्तमा क्षिप्तामिषीकाङ्काकस्य कोपादेकाक्षिशातनीं मनःशिलायास्तिलको गण्डपार्श्वे निवेशितः त्वया प्रणष्टे तिलके तं किल स्मर्तुमर्हसि सवीर्यवान् कथं सीतां हृतां समनुमन्यसे वसन्तीं रक्षसां मध्ये महेन्द्रवरुणोपमः एष चूडामणिर्दिव्यो मया सुपरिरक्षितः एतं दृष्ट्वा प्रहृष्यामि व्यसने त्वामिवानघ एष निर्यातितः श्रीमान् मया ते वारिसम्भवः अतः परं न शक्ष्यामि जीवितुं शोकलालसा असह्यानि च दुःखानि वाचश्च हृदयच्छिदः राक्षसीनां सुघोराणां त्वत्कृते मर्षयाम्यहम् धारयिष्यामि मासन्तो जीवितं शत्रुसूदन मासादूर्ध्वं न जीविष्ये त्वया हीना नृपात्मज
घोरो राक्षसराजोऽयं दृष्टिश्च न सुखामयी त्वाञ्च श्रुत्वा विषज्जन्तं न जीवेयमहं क्षणम् वैदेह्यावचनं श्रुत्वा करुणं साश्रुभाषितम् अथाब्रवीन्महातेजा हनुमान् मारुतात्मजः त्वच्छोकविमुखो रामो देवि सत्येन ते शपे रामे दुःखाभिभूते तु लक्ष्मणः परितप्यते कथञ्चिद्भवति दृष्टा न कालः परिशोचितुम् इमं मुहूर्तं दुःखानामन्तं द्रक्ष्यसि भामिनि तावुभौ पुरुषव्याघ्रौ राजपुत्रावरिन्दमौ त्वद्दर्शनकृतोत्साहौ लङ्कां भस्मीकरिष्यतः हत्वा च समरे क्रूरं रावणं सह बान्धवम् राघवौ त्वां विशालाक्षी स्वां पुरीं प्रापयिष्यतः यत्तु रामो विजानीयादभिज्ञानमनिन्दिते प्रीतिसञ्जननं तस्य भूयस्त्वं दातुमर्हसि सा ब्रवीद्दत्तमेवेति मयाभिज्ञानमुत्तमम् एतदेव हि रामस्य दृष्ट्वा मत्केशभूषणम् श्रद्धेयं हनुमान् वाक्यं तव वीर भविष्यति सतं मणिवरं गृह्य श्रीमान् प्लवगसत्तमः प्रणम्य शिरसा देवीं गमनायोपचक्रमे तमुत्पातकृतोत्साहमवेक्ष्य हरिपुङ्गवम् वर्धमानं महावेगमुवाच जनकात्मजा अश्रुपूर्णमुखी दीना बाष्पगद्गदया गिरा हनुमन्सिंहसङ्काशौ भ्रातरौ रामलक्ष्मणौ सुग्रीवं च सहामात्यं सर्वान् ब्रूयाह्यनामयम् यथा च स महाबाहुर्मां तारयति राघवः अस्माद्दुःखाम्बुसंरोधात् त्वं समाधातुमर्हसि इमं च तीव्रं मम शोकवेगं रक्षोभिरेभिः परिभर्त्सनं च ब्रूयात्सु रामस्य गतः समीपम् शिवश्च तेऽध्वास्तु हरिप्रवीर स राजपुत्र्या प्रतिवेदितार्थः कपिः कृतार्थः परिहृष्टचेताः अल्पावशेषं प्रसमीक्ष्य कार्यं दिशं ह्युदीचीं मनसा जगाम इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 40 सर्गः। 41 सर्गः। स च वाग्भिः प्रशस्ताभिर्गमिष्यन् पूजितस्तया तस्माद्देशादपक्रम्य चिन्तयामास वानरः अल्पशेषमिदं कार्यं दृष्टेयमसि ते क्षणा त्रीनुपायानतिक्रम्य चतुर्थ इह दृश्यते न सामरक्षस्सु गुणाय कल्पते न दानमर्थोपचितेषु युज्यते न भेदसाध्या बलदर्पिता जनाः पराक्रमस्त्वेव ममेह रोचते न चास्य कार्यस्य पराक्रमादृते विनिश्चयः कश्चिदिहोपपद्यते हतप्रवीरास्तु रणे हि राक्षसाः कथञ्चिदीयुर्यदि हाद्यमार्दवम्
कार्ये कर्मणि निर्दिष्टे यो बहून्यपि साधयेत् पूर्वकार्याविरोधेन सकार्यं कर्तुमर्हति न ह्येकः साधको हेतुः स्वल्पस्यापीह कर्मणः यो ह्यर्थं बहुधा वेद स समर्थोऽर्थसाधने इहैव तावत् कृतनिश्चयो ह्यहं यदि व्रजेयं प्लवगेश्वरालयम् परात्मसम्मर्दविशेषतत्त्ववित्ततः कृतं स्यान्मम भर्तृशासनम् कथन्नु खल्वद्य भवेत् सुखागतं प्रसह्य युद्धं मम राक्षसैः सह तथैव खल्वात्मबलं च सारवत् सम्मानयेन्मां च रणे दशाननः ततः समासाद्य रणे दशाननं समन्त्रिवर्गं सबलप्रयायिनं हृदि स्थितं तस्य मतं बलं च वै सुखेन मत्वाहमितः पुनर्व्रजे इदमस्य नृशंसस्य नन्दनोपममुत्तमं वनन्नेत्रमनःकान्तं नानाद्रुमलतायुतम् इदं विध्वंसयिष्यामि शुष्कं वनमिवानलः अस्मिन् भग्ने ततः कोपं करिष्यति दशाननः ततो महत्साश्वमहारथद्विपं बलं समादेक्ष्यति राक्षसाधिपः त्रिशूलकालायसपट्टसायुधं ततो महद्युद्धमिदं भविष्यति अहं तु तैः संयति चण्डविक्रमैः समेत्य रक्षोभिरसह्य विक्रमः निहत्य तद्रावणचोदितं बलं सुखं गमिष्यामि कपीश्वरालयम् ततो मारुतवत्क्रुद्धो मारुतिर्भीमविक्रमः ऊरुवेगेन महता द्रुमान् क्षेप्तुमथारभत ततस्तु हनुमान् वीरो बभञ्जप्रमदावनं मत्तद्विजसमाघुष्टं नानाद्रुमलतायुतं तद्वनं मथितैर्वृक्षैर्भिन्नैश्च सलिलाशयैः चूर्णितैः पर्वताग्रैश्च बभूवाप्रियदर्शनम् नानाशकुन्तविरुतैः प्रभिन्नैः सलिलाशयैः ताम्रैः किसलयैः क्लान्तैः क्लान्तद्रुमलतायुतं न बभौ तद्वनं तत्र दावानलहतं यथा व्याकुलावरणारेजुर्विह्वला इव तालताः लतागृहैश्चित्रगृहैश्च नाशितैर्महोरगैर्व्यालमृगैश्च निर्धुतैः शिलागृहैरुन्मथितैस्तथा गृहैः प्रनष्टरूपं तदभून्महद्वनम् सा विह्वला शोकलता प्रताना वनस्थली शोकलता प्रताना जाता दशास्य प्रमदावनस्य कपेर्बलाद्धिप्रमदावनस्य सतस्य कृत्वार्थपतेर्महाकपिर्महद्वलीकं मनसो महात्मनः युयुत्सुरेको बहुभिर्महाबलैः श्रियाज्वलंस्तोरणमास्थितः कपिः इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे एकचत्वारिंशः सर्व एक चत्वा मतलब